मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो
मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मंगलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मंगल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो
मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मङ्गलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मङ्गल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मङ्गलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मङ्गल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अंगारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मङ्गलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मङ्गल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो
मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अङ्गारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मङ्गलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मङ्गल यस्येदामपथिं स्तोत्रम् ऋणं मुक्तो मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजस्तन्वी चष्टो भीतिनाशनः रक्तमाल्याम्बरधरः शूलशक्तिधनुर्धरः अत्यन्तदयितो देवः सर्वकष्टविनाशनः अङ्गारको महाभागो भगवन् भक्तिवत्सलः सर्वपापप्रशमनः सर्वरोगनिवारणः सर्वशत्रुविनाशाय सर्वकष्टनिवारणः ऋणहर्ता च भगवान् मङ्गलो भूमिपुत्रकः नमोऽस्तु ते महाभाग ऋणमोचक मङ्गल यस्येदामपथिं स्तोत्रम्